नमस्कारः मित्राणि, अद्य अहम् एकां संस्कृतकथां वदामि। कथायाः नाम चतुरः काकः इति। एकः काकः अस्ति। सः बहु तृषितः, जलार्थं भ्रमति। तदा ग्रीष्मकालः, कुत्रापि जलं नास्ति। काकः कष्टेन बहु दूरं गच्छति। तत्र सः एकं घटं पश्यति। काकस्य अतीव सन्तोषः भवति, किन्तु घटे स्वल्पमेव जलमस्ति। जलं कथं पिबामि इति काकः चिन्तयति। सः एकम् उपायं करोति। शिलाखण्डान् आनयति, घटे पूरयति। जलम् उपरि आगच्छति। काकः सन्तोषेण जलं पिबति, ततः गच्छति। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः, पुनर्मिलामः।